चरितं फस्ट् रागं फस्ट् श्लोकम्। हिरण्याक्षे पौत्रिप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुः अमरारातिसदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परीक्षुन्दन्निन्द्रादहरतदिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैः तत्राप्यखिलभुवनान्ते च मृगयन् भिया यातं हत्वा स खलु जितकाशीनिववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेः अधिगतभवद्भक्तिमहिमा स वै जात्यादैत्यः शिशुरपि समेत्य त्वयि गतस्त्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदम् अभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्ठेऽथ तनये भवद्भक्तिं वर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिवदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽपि अनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽपि अहह परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वा किमपि न निपीडामवभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरोक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत गुरोश्चासान्निध्ये स पुनरनुगान्दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत पिता शृण्वन् बालप्रकरमखिलं त्वस्तुतिपरं रुषान्दः प्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् स्तम्भे घट्टयतो हिरण्यकशिपोः
कर्णौ समाचोर्णयन् आघोर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु। सर्वे जना सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। सर्वत्र नामसङ्कीर्तनं गोविन्द गोविन्द।